श्रद्धावानसूयश्च शृणुयादपि यो नरः सोऽपि मुक्तः शुभाल्लोकान् प्राप्नुयात् पुण्यकर्मणा श्रद्धावान् अनसूयः च शृणुयात् अपि

सोऽपि मुक्तः शुभाल्लोकान् प्राप्नुयात् पुण्यकर्मणाम् प्राप्नुयात् श्रद्धावाननसो यश्च शृणुयादपि यो नरः श्रद्धावाननसो यश्च शृणुयादपि यो नरः सोऽपि मुक्तशुभाल् लोकान् प्राप्नुयात् पुण्यकर्मणाम् सोऽपि मुक्तशुभाल् लोकान् प्राप्नुयात् पुण्यकर्मणाम् श्रद्धावाननसो शृणुयादपि यो नरः सोऽपि मुक्तः शुभा प्राप्नुयात् पुण्यकर्मणाम् श्रद्धावाननसूयश्च शृणुयादपि यो नरः सोऽपि मुक्तः शुभा प्राप्नुयात् पुण्यकर्मणाम्